नमो नमः। क्षणशः कणशश्चैव विद्यामर्थञ्च साधयेत्। क्षणत्यागे कुतो विद्या कणत्यागे कुतो धनम् इत्येकं सुभाषितं वर्तते। वस्तुतः क्षणत्यागे कुतो विद्या इत्यस्य ज्ञानार्जनम् इत्यर्थः। कुतः तस्य ज्ञानार्जनम् इति, केन प्रकारेण ज्ञानं सः सम्पादयेत् इति अभिप्रायः। किन्तु अधुना बहवः ज्ञानार्जनं न कुर्वन्ति, विद्यार्जनं न कुर्वन्ति। किं तर्हि इति चेत् लौकिकभाषायां कथ्यते उन्नतशिक्षणम् इति। याः श्रेष्ठाः पदव्यः सन्ति ताः पदव्यः सम्पाद्यन्ते, प्रमाणपत्राणि सम्पाद्यन्ते। ज्ञानं तु बहूनां शून्यमेव। किन्तु यथा तत्र ज्ञानार्जनं क्रियते तथैव प्रमाणपत्रमपि सम्पाद्येत, अन्यथा ज्ञानार्जनस्य मौल्यमेव न भवति। मौल्यं नाम मूल्यस्य भावः, मौल्यं न भवति। अतः ज्ञानार्जनं कृत्वा पदव्यः अपि सम्पाद्येरन्। यथा पदव्यः सम्पाद्येरन् तथैव विद्यापि सम्पाद्येत। तेन पुरुषस्य सार्थक्यं संजायते। सम्प्रति विद्यावारिधिविषये एव किञ्चित् प्रतिपाद्यते। तत्र शोधच्छात्राणाम् अनुकूलाय भवेदिति आशंसया मया कथ्यते। वेदान्तं नाम त्रिविधम् अस्ति इति उच्यते। यदि शक्तिविशिष्टाद्वैतमपि स्वीक्रियेत तर्हि चतुर्विधं भवति, अन्यथा त्रिविधम्। अद्वैतवादिनः, द्वैतवादिनः, विशिष्टाद्वैतवादिनः इति। सम्प्रति मया विशिष्टाद्वैतमतं समाश्रित्य किञ्चित् भाष्यते। तत्र शङ्कराचार्याणां विरोधः कर्तव्यः इत्यनया आशया न भाष्यते। तत्र शोधच्छात्राः किं कुर्वन्ति? अद्वैतसिद्धान्तं ये पठन्ति ते अद्वैतरीत्या द्वैतं विशिष्टाद्वैतञ्च तिरस्कुर्वन्ति। ये द्वैतम् अधीयते ते सर्वेपि अद्वैतं विशिष्टाद्वैतञ्च निरस्यन्ति। ये विशिष्टाद्वैतम् अधीयन्ति ते अद्वैतं द्वैतञ्च
तिरस्कुर्वन्ति तिरश्चिकीर्षन्ति। अतः अत्र विशिष्टाद्वैतमतं समाश्रित्य किञ्चित् भाष्यते। शंकराचार्यैः ब्रह्ममयं जगत् इत्यभ्यधायि ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति। ब्रह्ममयं जगत् इति तैरेव प्रत्यपादि पश्चात् जगन्मिथ्या इति अभ्यधायि। एवञ्च ब्रह्ममयस्य जगतः एव मिथ्यात्वं समजनि खलु। को वायं सिद्धान्तः इत्थं पृच्छन्ति विशिष्टाद्वैतिनः। अतः ब्रह्ममयं जगत् इत्युक्त्वा जगन्मिथ्या इत्युच्यते। अनेन ब्रह्मणः मिथ्यात्वं तत्र प्रतिपादितं भवति। अतः कथञ्चित् अद्वैतसिद्धान्तः तिरस्क्रियेत गत्यन्तरं न विद्यते। तत्र मोक्षप्रतिपादनं तु सम्यगेव कृतम् अस्ति। यथा तत्र शुद्धे जले अपरः शुद्धजलबिन्दुः निक्षिप्येत तर्हि निक्षिप्तः शुद्धजलबिन्दुः पृथक् कर्तुं न शक्यते इति शंकरभगवत्पादैः व्याख्यातं वर्तते। स एव मोक्षः इति। नाम जीवात्मा स्वकीयम् अज्ञानरूपम् आवरणं दूरीकृत्य ब्रह्मणा सह एकीभवति इति भावः। अयम् अद्वैतिनां सिद्धान्तः। किन्तु जगन्मिथ्या इति वचनेन ब्रह्मणः एव मिथ्यात्व कथनात् सः सिद्धान्तः कथञ्चित् तिरस्कार्यो भवति। अस्तु तर्हि द्वैतवादः महाविष्णुः स एव जगदिदं सृजति परिपालयति अन्ते लयमपि करोति इति वक्तुं शक्येत। किन्तु मोक्षसिद्धान्तः द्वैतमते कथम् अस्ति इति यदि विचार्यते तदा ज्ञायते तैः मोक्ष एव न प्रतिपाद्यते इति। कथं तत् इति चेत् मोक्षो नाम बन्धनाभावः बन्धाभावः। यत्र बन्धनं नास्ति तत्र मोक्षः इति व्यवह्रियते। किन्तु द्वैतिभिः किं क्रियते? मोक्षे प्राप्ते सति विष्णोः सायुज्यं लभ्यते, सारूप्यं लभ्यते इत्यादिकं प्रतिपाद्यते तैः। सायुज्यं सारूप्यं नाम तत्र विष्णोः पादतले एव स्थित्वा सदा
विष्णोः सेवां कुर्यात् स एव मोक्षः। यदि मोक्षसमनन्तरमपि विष्णोः पादतले तिष्ठति सः, तर्हि तस्य मोक्षत्वं कथङ्कारं प्रतिपादयितुं शक्यते? सोऽपि एकः बन्धः खलु, तदपि एकं बन्धनं खलु। अतः मोक्षे मोक्षत्वाभावः तैः प्रतिपादितो भवति। अतः द्वैतिनां सिद्धान्तः यः मोक्षसिद्धान्तः वर्तते सोऽपि तिरस्क्रियते। अन्ते तैः विशिष्टाद्वैतम् इति नूतनः सिद्धान्तः प्रतिपाद्यते। किं तत् इति चेत् बृहदारण्यके प्रायः सम्यक् न स्मरामि, किन्तु प्रायः बृहदारण्यके तत्र अन्तर्यामि ब्राह्मणम् इति वर्तते। नाम जीवात्मनि पुनः अन्तर्यामित्वेन परमात्मा वर्तते इति भावः। अयं विचारः तत्र शङ्करभगवत्पादैः एवं मध्वाचार्यैः न प्रतिपादितः। अतः तत्र ज्ञानेन मोक्षः अथवा मोक्षे सति परमात्मना सह एकीभावः इत्यस्मिन् विषये विरोधो न वर्तते। अतः तत्र अद्वैतम् इत्येव व्यवहारः, अद्वैतसिद्धान्तः इति। किन्तु जीवात्मनि परमात्मा वर्तते, अन्तर्यामित्वेन परमात्मा वर्तते। अतः तत्र विशिष्टम् अद्वैतम् इति व्याख्यातं, विशिष्टाद्वैतम् इति। तत्र मोक्षं प्राप्तुं ज्ञानमेव सम्पाद्येत इति अस्मिन् सिद्धान्ते नियमो नास्ति। शङ्कराचार्यैस्तु ज्ञानेनैव हि कैवल्यम् इति प्रत्यपादि। किन्तु रामानुजाचार्याः इत्थं प्रत्यपत्सता ज्ञानेन यथा मोक्षः सम्पाद्येत तथैव भक्त्या प्रपत्या मोक्षः सम्पाद्येत इति। तत्र प्रपत्तिर्नाम शरणागतिः इति। इयं शरणागतिः प्रायः सर्वैरपि आश्रिता वर्तते। यदा पूजां कृत्वा अन्ते नमस्कारः क्रियते तदानीम् अन्यथा शरणं नास्ति त्वमेव शरणं मम इति कथ्यते। अयञ्च मन्त्रः स्मार्तैः अपि कथ्यते, मध्वसम्प्रदायस्थैः अपि कथ्यते, एवं प्रायः विशिष्टाद्वैतवादिभिः अपि कथ्यते। अतः अन्यथा शरणं नास्ति त्वमेव शरणं मम, त्वमेव मम शरणम् इति। अयं भावः एव शरणागतिः, न त्वन्यत्। प्रपत्तिः इत्यपि कथ्यते। एवं भक्तिः यदि ईदृशी भावना स्यात्, त्वमेव मम शरणम् इति भावना स्यात्, तर्हि तत्र भक्तिरपि स्यात्। भक्त्या विना यदि उच्येत तर्हि तत्र शरणागतित्वमेव न भवति।
अतः भक्तिः प्रपत्तिः द्वे पदव्यौ मोक्षस्य इति विशिष्टाद्वैतसिद्धान्ते अभ्यधायि। यदा अस्माभिः त्रयाणां वेदान्तानां सिद्धान्तः विचार्यते, मोक्षसिद्धान्तः विचार्यते, तदा विशिष्टाद्वैतसिद्धान्तः एव उचिततरः इति प्रतिभाति। इत्थं तत्र ये विशिष्टाद्वैतसम्प्रदाये विद्यावारिधिं सम्पादयितुं यतमानाः शोधच्छात्राः वर्तन्ते, तैः अवश्यम् इत्थम् अभ्युपगम्येत। यदि ईदृशं ज्ञानं न स्यात् तर्हि तत्र विशिष्टाद्वैतस्य महिमा तैः नाभ्युपगतो भवति। एकैकं विषयम्, एकैकं पदम्, एकैकं वाक्यं स्वीकृत्य कुत्र दोषो वर्तते, कुत्र दोषो न वर्तते, कुत्र अतिव्याप्तिर्भवति, कुत्र अव्याप्तिर्भवति इत्यादिकं सम्यक् विचार्य तत्र सिद्धान्तः प्रतिपाद्येत। अयमेव सिद्धान्तः श्रेष्ठतमो भवितुमर्हति। इत्थं शोधच्छात्राः एकैकं सिद्धान्तमपि सम्यक् विचार्य शोधप्रबन्धे स्वकीयम् अभिप्रायं मंडयन्तु, समुपस्थापयन्तु इति सर्वान् शोधच्छात्रान् आशास्य अस्मात् लघूपन्यासात् विरमामि। नमो नमः। धन्यवादाः।